श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डं चतुर्दशः सर्गः। पुत्रशोकार्दितं पापा विसंज्ञं पतितं भुवि विचेष्टमानम् उत्प्रेक्ष्य ऐक्ष्वाकम् इदमब्रवीत्। पापं कृत्वेव किमिदं मम संश्रुत्य संश्रवम्। शेषे क्षितितले सन्नः स्थित्यां स्थातुं त्वमर्हसि। आहुः सत्यं हि परमं धर्मं धर्मविदो जनाः। सत्यमाश्रित्य च मया त्वं धर्मं प्रतिचोदितः। संश्रुत्य शैब्यः श्नेनाय स्वां तनुं जगतीपतिः। प्रदाय पक्षिणे राजा जगाम गतिमुत्तमां। तथा हलर्कतेजस्वी ब्राह्मणे वेदपारगे। याचमाने स्वके नेत्रे उद्धृत्या विमना ददौ। सरितां तु पतिः स्वल्पां मर्यादां सत्यमन्वितः। सत्यानुरोधात् समये वेलां स्वां नातिवर्तते। सत्यमेकपदं ब्रह्म सत्ये धर्मः प्रतिष्ठितः। सत्यमेवाक्षया वेदाः सत्येनावाप्यते परम्। सत्यं समनुवर्तस्व यदि धर्मे धृता मतिः। सवरः सफलो मेस्तु वरदो ह्यसि सत्तमा। धर्मस्यैवाभिकामार्थं मम चैवाभिचोदनात्। प्रव्राजय सुतं रामं त्रिः खलु त्वां ब्रवीम्यहम्। समयं च ममार्येमं यदि त्वं न करिष्यसि। अग्रतस्ते परित्यक्ता परित्यक्ष्यामि जीवितम्। एवं प्रचोदितो राजा कैकेय्या निर्विशङ्कया। नाशकत् पाशमुन्मोक्तुं बलिरिन्द्रकृतं यथा। उद्भ्रान्तहृदयश्चापि विवर्णवदनोऽभवत्। सधुर्यो वै परिस्पन्दन् युगचक्रान्तरं यथा। विकलाभ्यां च नेत्राभ्याम् अपश्यन्निव भूमिपः। कृच्छ्राद्धैर्येण संस्तभ्य कैकेयीम् इदमब्रवीत्। यस्ते मन्त्रकृतः पाणिः अग्नौ पापे मया धृतः। सन्त्यजामि स्वजं चैव तव पुत्रं सह त्वया। प्रयाता रजनी देवी सूर्यस्योदयनं प्रति। अभिषेकाय हि जनः त्वरयिष्यति मां ध्रुवम्। रामाभिषेकसंभारैः तदर्थम् उपकल्पितैः। रामः कारयितव्यो मे मृतस्य सलिलक्रियां। सपुत्रया त्वया नैव कर्तव्या सलिलक्रिया। व्याहन्तास्य शुभाचारे यदि रामाभिषेचनं। न शक्तोऽद्यास्म्यहं द्रष्टुं
दृष्ट्वा पूर्वं तथा मुखं हतहर्षं तथानन्दं पुनर्जन्म वाङ्मुखं तां तथा ब्रुवतस्तस्य भूमिपस्य महात्मनः प्रभाता शर्वरी पुण्या चन्द्रनक्षत्रमालिनी ततः पापसमाचारा कैकेयी पार्थिवं पुनः उवाच परुषं वाक्यं वाक्यज्ञारोषमूर्छिता किमिदं भाषसे राजन् वाक्यं गररुजोपमम् आनाययितुम् अक्लिष्टं पुत्रं राममिहार्हसि स्थाप्य राज्ये मम सुतं कृत्वा रामं वनेचरं निःसपत्नां च मां कृत्वा कृतकृत्यो भविष्यसि स तुन्न इव तीक्ष्णेन प्रतोदेन हयोत्तमः राजा प्रचोदितो भीक्ष्णं कैकेय्या वाक्यमब्रवीत् धर्मबन्धेन बद्धोऽस्मि नष्टा च मम चेतना ज्येष्ठं पुत्रं प्रियं रामं द्रष्टुमिच्छामि धार्मिकम् ततः प्रभातां रजनीम् उदिते च दिवाकरे पुण्ये नक्षत्रयोगे च मुहूर्ते च समागते वसिष्ठो गुणसम्पन्नः शिष्यैः परिवृतस्तथा उपगृह्याशु सम्भारान् प्रविवेश पुरोत्तमम् सिक्तसम्मार्जितपथां पताकोत्तमभूषितां संहृष्टमनुजोपेतां समृद्धविपणापणां महोत्सवसमायोक्तां राघवार्थे समुत्सुकां चन्दना गुरुधूपैश्च सर्वतः परिधूमितां तां पुरीं समतिक्रम्य पुरन्दरपुरोपमां तदर्शान्तः पुरं श्रीमान् नानाध्वजगणायुतं पौरजानपदाकीर्णं ब्राह्मणैरूपशोभितं यष्टिमद्भिः सुसम्पूर्णं सदश्वैः परमार्चितैः तदन्तः पुरमासाद्य व्यतिचक्राम तं जनं वसिष्ठः परमप्रीतः परमर्षिभिरावृतः स त्वपश्यद्विनिष्क्रान्तं सुमन्त्रं नाम सारथिं द्वारे मनुजसिंहस्य सचिवं प्रियदर्शनम् तम् उवाच महातेजाः सूतपुत्रं विशारदम् वसिष्ठः क्षिप्रमाचक्ष्व नृपतेर्मामिहागतम् इमे गङ्गोदकघटाः सागरेभ्यश्च काञ्चनाः औदुम्बरं भद्रपीठम् अभिषेकार्थमाहृतम् सर्वबीजानि गन्धाश्च रत्नानि विविधानि च क्षौद्रं दधिघृतं लाजा दर्भाः सुमनसः पयः अष्टौ च कन्यारुचिरा मत्तश्च वरवारणः चतुरश्वो रथः श्रीमान् निस्त्रिंशो धनुरुत्तमम् वाहनं नरसंयुक्तं छत्रं च शशिसन्निभम् श्वेते च वालव्यजने भृङ्गारं च हिरण्मयम् हेमदामपि नद्धश्च
ककुद्यान् पाण्डुरो वृषः केसरी च चतुर्दंष्ट्रो हरिश्रेष्ठो महाबलः सिंहासनं व्याघ्रतनुः समिधश्च हुताशनः सर्वे वादित्रसङ्घाश्च वेश्याश्चालङ्कृताः स्त्रियः आचार्या ब्राह्मणा गावः पुण्याश्च मृगपक्षिणः पौरजानपदश्रेष्ठा नैगमाश्च गणैः सह एते चान्ये च बहवः प्रीयमाणाः प्रियं वदाः अभिषेकाय रामस्य सह तिष्ठन्ति पार्थिवैः त्वरयस्व महाराजं यथा समुदिते हनि पुष्ये नक्षत्रयोगे च रामो राज्यमवाप्नुयात् स समीपस्थितो राज्ञः तामवस्थामजज्ञिवान् वाग्भिः परमतुष्टाभिः अभिष्टोतुं प्रचक्रमे ततः सूतो यथा पूर्वं पार्थिवस्य निवेशने सुमन्त्रः प्राञ्जलिर्भूत्वा तुष्टाव जगति पतिम् यथा नन्दति तेजस्वी सागरो भास्करोदये प्रीतः प्रीतेन मनसा तथा नन्दयनस्ततः इन्द्रमस्यां तु वेलायाम् अभितुष्टावमातलिः सोऽजयद्दानवान् सर्वांस्तथा त्वां बोधयाम्यहम् वेदाः सहाङ्गा विद्याश्च यथा ह्यात्मभुवं प्रभुं ब्रह्माणं बोधयन्त्यद्य तथा त्वां बोधयाम्यहम् आदित्यः सह चन्द्रेण यथा भूतधरां शुभां बोधयत्यद्य पृथिवीं तथा त्वां बोधयाम्यहम् उत्तिष्ठ सुमहाराज कृतकौतुकमङ्गलः विराजमानो वपुषा मेरोरिव दिवाकरः सोमसूर्यौ च काकुत्स्थ शिववैश्रवणावपि वरुणश्चाग्निरिन्द्रश्च विजयं प्रदिशन्तु ते गता भगवती रात्रिः कृतं कृत्यमिदं तव बुध्यस्व नृपशार्दूल कुरु कार्यमनन्तरम् उदतिष्ठत रामस्य समग्रम् अभिषेचनम् पौरजानपदाश्चापि नैगमश्च कृताञ्जलिः स्वयं वसिष्ठो भगवान् ब्राह्मणैः सह तिष्ठति क्षिप्रमाज्ञाप्यतां राजन् राघवस्याभिषेचनम् यथा ह्यपालाः पशवो यथा सेना ह्यनायका यथा चन्द्रं विना रात्रिः यथा गावो विना वृषम् एवं हि भविता राष्ट्रं यत्र राजा न दृश्यते एवं तस्य वचः श्रुत्वा सान्त्वपूर्वम् इवार्थवत् अभ्यकीर्यत शोकेन भूय एव महीपतिः ततस्तु राजा तं सूतं सन्नहर्षः सुतं प्रति शोकरक्ते क्षणः श्रीमान् उद्विग्नोवाच धार्मिकः वाक्यैस्तु खलु मर्माणि मम भूयो निकृन्तसि सुमन्त्रः करुणं श्रुत्वा दृष्ट्वा दीनं च पार्थिवं प्रगृहीताञ्जलिः किञ्चित्
तस्माद्देशादपाक्रमत् यदा वक्तुं स्वयं दैन्यान् न शशाक महीपतिः तदा सुमन्त्रं मन्त्रज्ञा कैकेयी प्रत्युवाचः सुमन्त्र राजा रजनीं रामहर्षसमुत्सुकः प्रजागर परिश्रान्तो निद्रावशमुपागतः तद्गच्छ त्वरितं सूत राजपुत्रं यशस्विनं राममानय भद्रं ते नात्र कार्या विचारणा अश्रुत्वा राजवचनं कथं गच्छामि भामिनि तच्छ्रुत्वा मन्त्रिणो वाक्यं राजा मन्त्रिणमब्रवीत् सुमन्त्र रामं द्रक्ष्यामि शीघ्रमानय सुन्दरं समन्यमानः कल्याणं हृदयेन ननन्द च निर्जगाम च स प्रीत्या त्वरितो राजशासनात् सुमन्त्रश्चिन्तयामास त्वरितं चोदितस्तया व्यक्तं रामाभिषेकार्थे इहायास्यति धर्मराट् इति सूतो मतिं कृत्वा हर्षेण महता पुनः निर्जगाम महातेजा राघवस्य दिदृक्षया सागरहृदसङ्काशात् सुमन्त्रोऽन्तः पुराच्छुभात् निष्क्रम्य जनसंबाधं ददर्श द्वारमग्रतः ततः पुरस्तात् सहसा विनिसृतो महीपतेर्द्वारगतान् विलोकयन् ददर्श पौरान् विविधान् महाधनान् उपस्थितान् द्वारमुपेत्य विष्ठितान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 14 सर्गः।